संघटनम् अस्मिन् मासे 18-19 दिनाङ्कयोः अस्माकं मातृसंस्थया संस्कृतभारत्या तेलङ्गाणप्रान्तसम्मेलनम् आयोज्यते। तदर्थम् आतेलङ्गाणं 33 जनपदेभ्यः सेवानिरताः अनुभवशीलिनः जीवने संस्कृतमेव स्वजीवनमिव यापयन्तः अनेके संस्कृतकार्यकर्तारः सम्मेलने भागं वहन्ति। वस्तुप्रदर्शनी, विज्ञानप्रदर्शनी, पुस्तकप्रदर्शनी, अस्माकं तेलङ्गाणप्रान्ते संस्कृतभारत्याः वर्धनम् इत्यादयः सन्दर्श्यन्ते। नैककार्यकर्तृभिः सांस्कृतिककार्यक्रमाः संस्कृतेन प्रदर्श्यन्ते। संस्कृतभाषासेवा प्रमुखाः पण्डिताः मान्याः अनेके सम्मेलने समाविशन्ति। प्रान्तसम्मेलनं वर्षत्रये एकवारम् आयोज्यते। अतः समोत्साहेन समागच्छामः, सम्मेलने भागं वहामः, वयं तत्र कार्यकर्तारः भवामः, यत्किञ्चिदपि कार्ये सहकुर्मः, सर्वान् मेलयामः, संस्कृतकुटुम्बेन संस्कृतपरिवारेण सह दिनद्वयं मिलित्वा जीवामः। जनवरी 18-19 दिनाङ्कयोः भविष्यमाणे प्रान्तसंस्कृतसम्मेलने भागं स्वीकर्तुम् आगच्छन्तु इति प्रार्थये। शुभं भूयात् भवदीयौ। अहं नरेन्द्र काप्रे, प्रान्ताध्यक्षः, तेलंगाणा संस्कृतभारती। चिलुकमर्रि लक्ष्मीनाथाचार्यः, उपाध्यक्षः।